वंदे संस्कृतमातरं। सर्वेभ्यः सुप्रभातं। स्वस्ति श्री शार्वरी आश्वयुज शुक्ल द्वितीयायाः भानुवासरस्य तदनुविंशत्युत्तर-द्विसहस्रवर्षस्य अक्टोबर् 18 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलंगाना। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचिका श्रीपूर्णा नूकल, वार्ता सम्पादकः श्री सामलमोहनवर्यः। अद्यतनवार्ताः। भारते विनिर्मिताः त्रिविध करोना निवारक सूचिकाः प्रयोगावस्थायां सन्ति। तासां तृतीय प्रयोग प्रक्रिया समाप्तेः समनन्तरमेव प्रथमम् आरोग्यकार्यकर्तृभ्यः, आरक्षकेभ्यः, पारिशुद्ध्यकार्मिकेभ्यश्च प्रदानाय केन्द्र सर्वकारः संसिद्धः अभवत्। तदनन्तरं देशे 23% जनेभ्यः अनारोग्य समस्याः अनुभूयमानेभ्यश्च प्रदातुं व्यचिन्तयत्। ह्यः भारते पोषकाहार संरक्षणार्थम् अस्माकं केन्द्र सर्वकारेण 8 विध अन्नग्रहणाय 17 विनूतन बीजानि भारतस्य कृषकेभ्यः समर्पितानि। एतानि बीजानि प्रजाभ्यः पोषकाहारं प्रदास्यन्ति। अतः ह्यस्तनदिनं कृषकरङ्गस्य ऐतिहासिकदिनम् इति वक्तुं शक्नुमः इति च गृहमन्त्री श्रीमान् अमित शाह वर्यः स्वस्य चटकगुहायां व्यलिखत्। बिहार निर्वाचनसन्दर्भे एकः पत्रकारः राजनैतिक अभ्यर्थिभ्यः भवतां कृते किम् अपेक्ष्यते इति प्रश्नकरणे सति नागेन्द्रप्रसाद नामकः एकः गृहनिर्माण कार्मिकः अस्मभ्यं सर्वकारपक्षतः अन्नं, वस्त्राणि, उपायनानि च न अपेक्ष्यन्ते। अस्मभ्यं केवलम् उत्तमशिक्षा एव अपेक्ष्यते इति अत्युत्तममुत्तरम् उक्तवान्। एतस्य उत्तरं श्रुत्वा अधुना भारते राजनैतिकविषयाणाम् उपरि प्रजाः समीचीनतया प्रतिस्पन्दन्ते इति अभिज्ञायते। उत्तरप्रदेशे हथ्रास् घटनायाः अनन्तरं महिलानां संरक्षणार्थं मुख्यमन्त्री श्रीमान् योगी आदित्यनाथ वर्यः मिशन् शक्ति नाम्नीं विनूतनां परियोजनाम् आरब्धवान्। एषा परियोजना राज्ये विद्यमाना प्रत्येका महिला अपि रक्षणं, सम्माननं च प्राप्नुयात् इत्यनया धारणया परिकल्पिता वर्तते। एतदर्थम् उत्तरप्रदेशे 35,500 आरक्षकालयेषु अभियोगस्वीकरणाय महिलारक्षिकाः समायोजिताः सन्तीति च मुख्यमन्त्री श्री योगी वर्यः अकथयत्। तेलुगुराज्येषु प्रमुखदुर्गादेवालयेषु दसरा शरन्नवरात्र्याः उत्सवाः ह्यः वैभवेन आरब्धाः। एते उत्सवाः अस्य मासस्य 17 दिनाङ्कात् आरभ्य 25 दिनाङ्कपर्यन्तं 9 दिनानि यावत् सञ्चाल्यन्ते। तेलङ्गाणायां ग्रामेषु प्रतिदिनं दुर्गादेवीं बतुकम्मरूपेण अलङ्कृत्य सर्वमहिलाः सोत्साहं 9 दिनानि यावत् क्रीडन्ति। नवरात्रिसन्दर्भे ह्यः विजयवाटिकायाम् इन्द्रकीलाद्रौ आलये दुर्गामाता स्वर्णकवचालङ्कृतदेवी रूपेण भक्तेभ्यः दर्शनम् अददात्। तथैव ह्यः श्रीशैले भ्रमराम्बिकादेवी नवदुर्गालङ्कारे भक्तेभ्यः आशीर्वचनं समददात्। तेलङ्गाणायां विशिष्टनिर्माणस्य गोल्कोण्डदुर्गस्य अन्ते विद्यमानस्य श्री जगदम्बिकायाः आलयस्य पुरतः स्थिता भित्तिः 20 पदात्मकं यावत् भाग्यनगरे निरन्तरवृष्टिकारणात् अपतत्। करोना कारणात् पर्यटकाः स्वल्पाः एव सन्ति इति कारणेन अपघातः न सञ्जातः। भाग्यनगरे गत कतिभ्यश्चित् दिनेभ्यः अतिवृष्टिकारणात् जलप्रलयः एव जातः। बहवः जनाः परम दुःखमाप्तवन्तः।
आगामि 20 वर्षेषु केवलं भाग्यनगरे एव इतोपि अत्यधिकवृष्टेः सम्भावना अस्ति। अतः तादृशीं परिस्थितिमपि सम्मुखीकर्तुं जलनिर्गमव्यवस्था इतोपि 30% यावत् संवर्धनीया भविष्यतीति च बिट्स् परिशोधिका स्वाती भगिनी समसूचयत्। इति वार्ताः। अद्यतनसुभाषितम्। आशायाः ये दासाः ते दासाः सर्वलोकस्य आशा येषां दासी तेषां दासाय ते लोकः। अर्थात् ये जनाः आशायाः अधीने भवन्ति ते लोकस्य एव अधीने भवन्ति। येषाम् आशा स्वस्य अधीने भवति तेषां लोकः एव स्वाधीने भवति इति। अस्तु, श्वः नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतस्य सेवनं कुरु, संस्कृताय जीवनं कुरु।